मित्रों नमः संस्कृताय। मैं शिव मिश्र केंद्रीय संस्कृत विश्वविद्यालय लक्ष्मणपुर परिसर से आप सभी लोगों का शास्त्री शिव मिश्र यूट्यूब समूह में हार्दिक स्वागत अभिनंदन करता हूं। आज योग दर्शन के कुछ महत्वपूर्ण महाप्रश्नोत्तर संग्रह को लेकर के मैं प्रस्तुत हुआ हूं, जो कि 73, 25 कोड और समस्त संस्कृत से संबंधित प्रतियोगी परीक्षाओं में पूछे गए प्रश्नों का संकलन है। आप लोग देखिए, अच्छा लगे शेयर करिए, लाइक सब्सक्राइब करिए। प्रस्तुत है दार्शनिकः योग व्याकरण चिकित्सा शास्त्राणां प्रवर्तकः पतञ्जलेः दार्शनिकग्रन्थस्य नाम भवति योगसूत्रम्। योगदर्शने तत्त्वसंख्या 26। पतञ्जलेः व्याकरणग्रन्थः कः? महाभाष्यः। व्यासभाष्यं कस्योपरि रचितम् अस्ति? योगसूत्रस्योपरि। योगदर्शने कति पादाः? 4। योगदर्शन में कितने पाद हैं? 4 पाद हैं। व्यासभाष्यं केन रचितं? व्यासदेवेन रचितं। व्यासभाष्यस्योपरि रचिता तत्त्ववैशारदीटीका केन रचिता? वाचस्पतिमिश्रेण रचिता। विविध विधि विवेक ग्रंथ केन प्रणीतं? मंडनमिश्रेण प्रणीतं। वाचस्पति मिश्रेण मंडन मिश्रस्य विधि विवेक ग्रंथस्योपरि कृता टीका का न्यायकणिका। हठयोगस्य अपरनाम भवति कौलाचारः। कौलाचाराधारेण मध्यमित्युक्ते किम्? ब्रह्मरन्ध्रचरितसुधा। ब्रह्मरन्ध्रचरितसुधा। योगवार्तिकं केन रचितं? विज्ञानभिक्षुणा। भास्वतीति व्यासभाष्यस्य टीका केन प्रणीता? हरिनन्दारण्यकेन। पतञ्जलेः योगसूत्रस्योपरि कृत राजमार्तण्ड इति वृत्तिग्रन्थः केन रचितः? भोजदेवेन। नारायणकृता सूत्रार्थ बोधनी कस्य वृत्ति ग्रन्थः? योगसूत्रस्य। पद चंद्रिका इति योगसूत्रस्य वृत्ति ग्रन्थः केन रचितः? अनन्तदेवेन। अनन्तदेवेन रचितः। मध्यमांसमीन मुद्रा मैथुनानि पंच मकराणि पदानि कुत्र व्रणितानि? कौलाचारे। मध्य मांसमीन मुद्रा मैथुनानि पंच मकाराणि पदानि कुत्र व्रणितानि? कौलाचारे। कौलाचारमते मांसं नाम किम भवति? मनः। मासं नाम किम भवति? मनः। मासा नाम किम भवति? मनः भवति। कौलाचारमते प्राणायामेन श्वास प्रश्वासगति साधकः किमुच्यते? मत्स्याहारी। परिणामकारणात् क्षिप्तगूढ़ विक्षिप्त एकाग्र निरुद्धावस्था कस्य भवन्ति? चित्तस्य। कस्य भवन्ति? चित्तस्य भवति। योगश्चित्त वृत्तिनिरोधः इति केनोक्तं? पतञ्जलिना। गुणाधारेण शान्त घोरगूढ़ा इति त्रयो भेदाः कस्याः भवन्ति? चित्तवृत्तेः। पतञ्जलि मते वृत्ति कतिविधा? 5 प्रमाण निद्रा विपर्य विकल्प स्मृति भेदाः कस्य भवन्ति? वृत्तेः। योगमते
प्रमाणानि कति त्रीणि प्रमाणानि योगमते मिथ्याज्ञानस्य को अर्थः विपर्ययः योगसूत्रस्य समाधिपादे कति सूत्राणि भवन्ति 51 इत्युक्ते 51 योगसूत्रस्य साधनपादे कति सूत्राणि सन्ति 55 इत्युक्ते 55 योगसूत्रस्य विभूतिपादे सूत्रसंख्या कति 33 31 32 33 34 इत्युक्ते 34 संख्या भवति सूत्रस्य अघोर संप्रदाय केन दर्शनेन सह संपृक्तः योगदर्शनेन सेश्वर सांख्यमेति कस्य दर्शनस्य नाम भवति योगदर्शनस्य नाम भवति योगदर्शनस्य नाम भवति योगदर्शने कति सूत्र संख्या कति 115 इत्युक्ते 15 याज्ञवल्क्य मतानुसारं योगदर्शनस्य प्रवक्ता कः हिरण्यगर्भः योग साधनस्य अंगानि कति 8 अंगानि सांख्यातिरिक्तं तत्त्वं योगदर्शने किम् ईश्वरः योगदर्शने किं भवति ईश्वरः भवति योगमते क्लेशः कतिविधः 5 क्लेशः अधोलिखितेषु कः यमस्य भेदो नास्ति संतोषः अधोलिखितेषु कः नियमस्य भेदो नास्ति तपः अधोलिखितेषु कः नियमस्य भेदः नास्ति अपरिग्रह अधोलिखितेषु योगी संप्रदायः कः नाथ संप्रदायः नाथपंथी कस्य योगस्याचार्यो भवति हठयोगस्य भोजवृत्ति कस्य ग्रंथस्य टीका भवति योगसूत्रस्य अधोलिखितेषु संप्रज्ञात समाधिना कस्याः सम्बद्धोऽस्ति विकल्पानुगतेः अभिनिवेशः कस्य क्लेशस्य परिभाषिकः अर्थः मृत्योर्भेदी इत्यस्य अधोलिखितेषु कस्य गणना संयमे भवति न भवति प्रत्याहारस्य योगसूत्रेण सह किमनः संबद्धं कैवल्यं किमनः संबद्धं कैवल्यं किम अनुबंध चतुष्टयेनानंतर भवति लक्षणम् अधोलिखितेषु योगवृत्तिर् न भवति आलस्यम् तस्य वाचकः प्रणवः इति कस्य दर्शनस्य सूत्रमिदं योगदर्शनस्य योगदर्शन समाधि सिद्धौ कति अंतराया निर्दिष्टा 9 कस्य गणना प्राणायामे न भवति विरेचकस्य तपः स्वाध्यायेश्वर प्रणिधनानि क्रियायोगः योगसूत्रे इति कर्मयोगलक्षणं कस्मिन् शास्त्रे वर्तते योगसूत्रे वर्तते अधोलिखितेषु गणना कस्य गणना क्लेशेषु न भवति निद्रायाः गणना क्लेशेषु न भवति अभिनिवेश शब्दस्य को अर्थः मृत्युभयं भवति अधोलिखितेषु किं यमे नान्तर्भवति तपः अधोलिखितेषु किं नियमे नान्तर्भवति अहिंसा वितर्क बाधने प्रतिपक्षभावनम् इति सूत्रे योगसूत्रे वितर्क शब्दस्य को अर्थः प्रतिकूलकल्पना
योगदर्शनाधारेण स्वाध्यायस्य किमफलम् इष्टदेवता संप्रयोगः। इष्टदेवता संप्रयोगः। तपः क्षीयते प्रकाशावरणम् इति सूत्रे किमुचितं प्राणायाम सिद्धौ त्रयमेकत्र संयमः इति सूत्रे त्रिक संयमाके धारणाध्यान समाधयः। योगदर्शने संप्रतज्ञात समाधि सिद्धौ बहिरंग साधनं किम प्राणायामः। ते समाध उपसर्गा व्युत्थाने सिद्धयः इति सूत्रे उपसर्गपदस्य कः अभिप्रायः? विघ्नम्। योगसूत्राधारेण सामान्यमनुष्यस्य कति कर्माणि भवन्ति? त्रीणि कर्माणि भवन्ति। त्रीणि। योगिनः कर्म कीदृशं भवति? अशुक्लाकृष्णम्। इस प्रकार से योग दर्शन के 65 प्रश्नोत्तरों को हमने जाना और देखा।